अथातः स्नेहाद्या व्याख्यास्यामः इति हस्माः भगवानात्रेयः सांख्ये संख्यातसंख्ये। सहासेनं पुनर्वसुम् जगद्धितार्थं पप्रच्छ वह्निवेशः स्वसंशयम्। कति मात्रा कथं माना काचकेषुपदिश्यते। कश्चकेभ्यो हितस्नेहः प्रकर्षस्नेहने च कः। स्नेहानां द्विविधा सौम्ययोनिस्थावरजङ्गमा। तिलः क्रियालाभिषुको बिभीतकश्चित्राभयैरण्डमधुकसर्षपा। कुसुम्भबिल्वारुक्मूलकातसी निकोचकाक्षोडकरञ्जशिग्रुका। स्नेहाशया स्थावरसञ्जितास्तथा शुरजङ्गमा। मत्स्यमृगा सपक्षिणः तेषां दधिक्षिरघृतामिष वसा स्नेहेषु मज्जा च तथोपदिश्यते। सर्वेषां तैलजातानां तिलतैलं विशिष्यते। बलार्थे स्नेहने चाग्र्यमैरण्डं तु विरेचने। घृतं पित्तानीलहरं रसशुक्रोजसाहितं। निर्वापणं रुद्धुकरं स्वरवर्णप्रसादनम्। मारुतघ्निं न च श्लेष्मवर्धनं बलवर्धनं। क्वच्चमुष्णं स्थिरकरं तैलं योनिविशोधनम्। पौरुषोपचये स्नेहे व्यायामे चष्यते वसा।
शुक्ररसश्लेष्ममेधो मज्जविवर्धनः मज्जाविशेषतो स्नाञ्च बलकृत् स्नेहनेहितः सोपशरदी पातव्यं वसा मज्जा च माधवे तैलं प्रावृषिनात्युष्णशीते स्नेहं पिबेन्नरः वातपित्ताधिको रात्रावुष्णे चापि पिबेन्नरः श्लेष्माधिको दिवा शीते पिबेच्चामलभास्करे अत्युष्णे वा दिवा पीतो वातपित्ताधिकेन वा मूर्छां पिपासामुन्मदं कामलां वा समीरये शीते रात्रो पिबन् स्नेहं नरश्लेष्माधिकोऽपि वा आनाहमरुचिं शूलं पण्डुतां वा संरुच्छति जलमुष्णं कृते पेयं यूषस्तैलेनोषस्यते वसामच्म्योऽस्तु मण्डस्यात् सर्वेषुष्णमथाम्बुवा ओदनश्च विलेपी च रसो मासं पयोदधि यवागुः सुक्षाको च यूषकाम्बलिकः खडः सप्तवस्तिलपिष्टं च मद्यं लेहास्तथैव च भक्षमभ्यञ्जनं बस्तिस्तथा चोत्तरबस्तयः गण्डूषकर्णतैलं च नस्तकर्णाक्षितर्पणं चतुर्विंशतिरित्येतः स्नेहस्य प्रविचारणा अच्छपेयस्तु यस्नेहो न तामाहुर्विचारणा स्नेहस्य सभिषग्दृष्टकल्पः प्राथमकल्पिकः रसैश्चोपहितस्नेहः समासव्यासयोगिभिः शरदिस्त्रिषष्टिधा संख्या प्राप्नोते कश्च केवलः एवमेताश्चतुष्षष्टे स्नेहाना प्रविचारणा ओकर्तु व्याधिपुरुषान् प्रयोजा जानता भवे अहोरात्रमः कृष्णमर्धां च प्रतीक्षते प्रधानामध्यमर्श्वा स्नेहमात्रा जरां प्रति इति तिस्रसमुद्दिष्टा मात्रा स्नेहस्य मनातः तासां प्रयोगान् वक्ष्यामि पुरुषं प्रति द्वन्द्वस्नेहनित्यायेच्छुत्पिपासासननरा पावकश्चोत्तमबलो येषायुर्यजुत्तमाबले गुल्मिनः सर्पदश्चाश्च विसर्पोपहताश्च ये उन्मत्ता कृच्छ्रमुद्राश्च गाढवर्चसेव च पिबेयुरुत्तमां मात्रां तस्या
वर्षिणी मात्रा सर्वमार्गानुसारिणी बल्या पुनर्नवकरी शरीरेन्द्रिये चेतसाम् हरुष्कस्फोटपीडका कण्डूपामाभिरर्दिता कुष्ठिनश्च रमीढाश्च वातशोणितिकाश्च ये नातिबद्धाशिनश्चैव मृत्युकोष्ठास्तथैव च विधेयुर्मध्यमा मात्रा मध्यमाश्चापि ये बले मात्रैषा मन्दविभ्रंशा न चातिबल्हारिणी सुखेन च स्नेहयति शोधनार्थे च युज्यते ये तु वृद्धाश्च वामाश्च सुकुमारा सुकोचिता रिक्तकोष्ठत्वमहितं येषां मन्दात्मयश्च ये जरातिसारकासाश्च येषां चिरसमुत्थिता स्नेहमात्रां पिबेयुस्ते ह्रस्वान्ये चावराबले जिह्वादे सुखा चैषा मात्रा स्नेहन बृंहणि दृश्यवल्या निराबाधा चिरं चाप्यनुवर्तत वातपित्तप्रकृतयो वातपित्तविकारिणः चक्षुकामाः क्षता क्षीणा वृद्धा बालास्तथा आयुप्रकर्षकामाश्च बलवर्णस्वरार्थिनः पुष्टिकामा प्रजाकामा सौकुमार्यार्थिमश्च ये नित्योजस्मृतिमेधाग्नि बुद्धीन्द्रियबलार्थिनः पिबेयुः सर्पिरार्ताश्च दाहशस्त्रविषाग्निभिः प्रहिद्धश्नेष्ममेदस्ताश्चलस्थूलगलोदराः वातव्याधिभिराविश्वा वातप्रकृतयश्च ये बलं तनुत्वं लघुता दृढतां स्थिरगात्रतां स्निग्धश्लक्ष्णतनुत्वत्तां ये च काङ्क्षन्ति देहिनः क्रमिकोष्ठा क्रूरकोष्ठास्तथा नाडीभिर्णिता पिबेयुः काले तैलं तैलोचिताश्च ये मार्दोपसहाये च रुक्षाभराध्वकर्षिता संशुष्करे तोरुधिरा निष्पीतकफमेदसः अस्थिसन्धिशिरास्नायुमर्मकोष्ठमहारुजः बलवान् मारुतो येषां खानि चावृत्य तिष्ठति महच्चाग्निबलं येषां वसासात्म्याश्च ये नरा तेषां स्नेहयितव्याना वसापानं विधीयते दीप्ताग्नयक्लेशसः खस्मरा स्नेहसेविनः वातार्ताः क्रूरकोष्ठाश्च स्नेहा मज्जानमाप्नुयुः येभ्यो हितो यो यः स्नेहः सपरिकीर्तितः स्नेहनस्य प्रकर्षौ तु सप्तरात्रत्रिरात्रका अस्वेद्या शोधयितव्याश्च रुक्षावातविकार
च चिन्तकः संशोधनादृते येषां रुक्षणं सम्प्रवक्ष्यते न तेषां स्नेहनं शस्तमुत्सन्नकफमेधसाम् अभिषण्णाननगुदा नित्यमन्दाग्नयश्च ये तृष्णमूर्च्छापरीताश्च गर्भिण्यस्तालुषोषिणः अन्नद्विषश्छर्दयन्तो जठरां गरार्दितः दुर्बराश्च प्रतान्ताश्च स्नेहगलानामदातुरा न स्नेह्या वर्तमानेषु न नस्तो बस्ति कर्मसु स्नेहपानात् प्रजायन्ते तेषां रोगाः सुदारुणा पुरुषं ग्रथितं वृक्षं वायुरप्रगुणो मृदुः पक्ताखरत्वं रोक्षं च गात्रस्य स्निग्धलक्षणम् वातानुलोम्यं दीप्तोऽग्निर्वर्च स्निग्धमसङ्गतं मार्दवं स्निग्धता चाङ्गे स्निग्धानामुपजायते अन्धुता गौरवं जड्यं पुरीशस्या विपक्वता तन्द्रीररुचिरुत्केशस्यादति स्निग्धलक्षणम् द्रवोष्णमनभिष्यन्ति भोज्यमन्नं प्रमाणतः नातिस्निग्धमसङ्कीर्णं श्वः स्नेहं पातुमिच्छता पिबेत् संशमनं स्नेहमन्नकाले त्रगौक्षितः शुद्ध्यर्थं पुनराहारे नैषे जीर्णे पिबेन्नरः उष्णोदकोपचारी स्यात् ब्रह्मचारी क्षपाशयः शुक्रमुत्रानिलोत्कारानुदीर्णांश्च दधारहे व्यायाममुच्चैर्वचनं क्रोधशोकौ हिमातपौ वर्जयेद प्रवातं च सेवेत शयनासनम् स्नेहं पीत्वा नरस्नेहं प्रतिभुञ्जान एव च स्नेहमिथ्योपचाराद्धिजायन्ते दारुणा गदा मृदुकोष्ठस्त्रिरात्रेण स्निहत्यच्छोपसेवया स्निहपिक्रूरक्रोष्ठस्तु सप्तरात्रेण मानवा गुडमिक्षुरसमस्तु क्षीरमुल्लोडितं दधि पायसं कृशरान् सर्पि काश्मरयत्रिफलारसम् द्राक्षारसं प्रीलुरसं जलमुष्णमथापि वा मद्यं वा तरुणं पीत्वा मृदुकोष्ठो विरिच्यते विरेचयन्ति नैतानि क्रूरको
भवति क्रूरकोष्ठस्य ग्रहणीयत्युल्बणानिला उदीर्णपित्तालल्पकफा ग्रहणी मन्दमारुता मृदुकोष्ठस्य तस्मात् स सुविरेचो नरः स्मृतः उदीर्णपित्ता ग्रहणी यस्य चाग्निबलं महत् भस्मी भवति तस्याशु स्नेहपीतोऽग्नितेजसा स जग्ध्वा स्नेहमात्रां तामोजः प्रक्षारयन् बली स्नेहाग्निरुत्तमां तृष्णं सोपसर्गामुदीरयेत् नालं स्नेहसमृद्धस्य शमायान्नं सुगुर्वपि स चेत् सुशीतं सलिलं नाशादयति दह्यते यथैवाशीविषः कक्षमध्यगः स्वविषाग्निना अजीर्णे यदि तु स्नेहे तृष्णा स्याच्छर्दयेद्भिषक् शीतोदकं पुनः पीत्वा भुक्त्वा रुक्षान्नमुल्लिखे न सर्पिः केवलं पित्ते पेयं सामे विशेषतः सर्वं ह्यनुर्जेद्देहं हत्वा संज्ञां च मारयेत् तन्द्रासोत्क्लेश आनाहो ज्वरस्तम्भो विसंज्ञता कुष्ठानि कण्डुः पाण्डुत्वं शोभार्षाच्च रुचिस्तृषा जठरं रहणी दोषास्तैमित्यं वाक्यनिग्रह शूलमामप्रदोषाश्च जायन्ते स्नेहविभ्रमात् तत्राप्युल्लेखनं शस्तं स्वेदत्कालप्रतीक्षणं प्रतिव्याधिबलं बुद्ध्वा स्रंसनमेव च तक्रारिष्टप्रयोगश्च रुक्षपानान्नसेवनम् मुत्राणां त्रिफलायाश्च स्नेहव्यापत्तिभेषजम् अकाले चाहितश्चैव मात्रया न च योजितः स्नेहो मिथ्योपचाराच्च व्यापद्येतातिसेवितः स्नेहात् प्रस्कन्दनं जन्तुस्त्रिरात्रो परतः पिबेत् स्नेहवद्रवमुष्णं च त्र्यहं भुक्त्वा रसौदनम् एकाहो परतस्तद्वद्भुक्त्वा प्रच्छर्दनं पिबेत् दृश्यात्मसंशोधनार्थे वृत्तिस्नेहे विरिक्तवत् स्नेहद्विषस्नेहनित्या मृदुकोष्ठाश्च ये नरः क्लेशासः मद्यनित्यास्तेषामिष्टविचारणा लावतैत्तिरमयूरः सवाराः कुखा गव्याजोरभ्रमात्स्याश्च रसाश्यु स्नेहनेहिता यवकोरकुलत्थाश्च स्नेहा सगुडशर्करा दाडिमं दधि सव्योषङ्गसंयोगसंग्रहः स्नेहेन्ति तिला पूर्वं जग्धा
असतील कम्बलिकास्तथा फाणितं शृङ्गवेरं च तैलं च सुरया सह पिबेद्रुक्षोभृतैर्मांसैर्नेयश्नियाच्च भोजनम् तेलं सुराय मण्डे नवसा मज्जानमेव वा पिबन्सफाणितं क्षीरं नर स्निह्यति वातिकः धारोष्णं स्नेहसंयुक्तं पीत्वा सशर्करं पयः नरस्निह्यति पीत्वा वसरं दघ्नसफाणितम् पाञ्चप्रशृतिकीटेयापायसो माशमिश्रकः क्षीरसिद्धो बहुस्नेहयेदचिरान्नरम् सर्पिस्तैलवसामज्जातण्डुलप्रसृतैः शुकृता पाञ्चप्रशृति की पेया पेया स्नेहनमिच्छुता रम्यानुपादकं मासं गुडं दधीपयस्तिलन् तुष्टिशोथि रमेहि च स्नेहनेन प्रयोजल स्नेहेर्यथर्हन्तां सिद्धै स्नेहयेदविकारिभिः पिप्पलीभिररिरीतक्या सिद्धैस्त्रिफलयापि वा द्राक्षामलकयूषाभ्यां दध्ना चाम्लेन साधयेत् व्योषगर्भं भिषक् स्नेहं पीत्वा स्निह्यति तन्नरः यवकोलकुलत्थानालसाक्षारसुरदधी क्षीरसर्पिश्च तत्सिद्धं स्नेहनीयं कृतोत्तमम् तैलमज्जवसा सर्पिर्बदरत्रिफलारसैः योनिशुक्रप्रदोषेषु साधयित्वा प्रयोजये प्रेमाप्यम् यथा वस्त्रं प्रस्रवत्यधिकं यथाग्निजीर्यति स्नेहस्त्रथा स्रवति चाधिकः यथा वायुक्लेद्यमृत्तिन्दमासिक्तन्तरया जलम् स्रवति संसते स्नेहस्तिल्खामरितसेवितः लवणोपहिता स्नेहा स्नेहयन्त्यचिरान्नरम् तथ्यभिष्यन्त्यरूक्षं च सूक्ष्ममुष्णं व्यवायि च स्नेहमग्रप्रयोजित तत् स्नेहमनन्तरम् स्नेहस्वेदोपपन्नः संशोधनं प्रेतरं स्नेहस्य यथा प्रश्नं भगवता व्याहृतं चान्द्रभागिना अत्सर् इत्यग्निवेशकृते